दृष्ट्वा तदापतच्छूलम् देवी शूलममुञ्चत तेन तच्छतधानीतम् शूलम् स च महासुरः हते तस्मिन् महावीर्ये महिषश्च चमूपतौ आजगामगजारूढश्चामरस्त्रिदशार्दनः सोऽपि शक्तिम् ममोचाथ देव्यास्तामम्बिकाद्रुतम् हुङ्काराभिहताम् भूमौ पातयामास निष्प्रभाम् भग्नाम् शक्तिम् निपतिताम् दृष्ट्वा क्रोधसमन्वितः चिक्षेप चामरः शूलम् बाणैस्तदपि साच्छिनत् ततः सिंहः समुत्पत्य गजकुम्भान्तरे स्थितः बाहुयुद्धेन युयुधे तेनोच्चैस्त्रिदशारिणा युध्यमानौ ततस्तौ तु तस्मान्नागान्महीङ्गतौ युयुधातेति संरब्धौ प्रहारैरतिदारुणैः ततो वेगात्खमुत्पत्य निपत्य च मृगारिणा करप्रहारेण शिरश्चामरस्य पृथक् कृतम् उदग्रश्चरणे देव्या शिलावृक्षादिभिर्हतः दन्तमुष्टितलैश्चैव करालश्च निपातितः देवी क्रुद्धा गदापातैश्चूर्णयामास चोद्धतम् बाष्कलम् भिन्दिपालेन बाणैस्ताम्रम् तथान्धकम् उग्रास्यमुग्रवीर्यम् च तथैव च महाहनुम् त्रिनेत्रा च त्रिशूलेन जघान परमेश्वरी।